ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं चतुष्षष्टितमः सर्गः। रामक्रोधः। सदीनो दीनया वाचा लक्ष्मणौ वाक्यमब्रवीन्। शीघ्रं लक्ष्मण जानीहि गद्वा गोदावरीं नदीम्। अपि गोदावरीं सीता पद्मान्यानयितुं गता। एवमुक्तस्तु रामेण लक्ष्मणः पुनरेव हि नदीं गोदावरीं रम्यां जगाम लघुविक्रमः। तां लक्ष्मणस्तीर्थवतीं विचित्वा राममब्रवीन्। नैनां पश्यामि तीर्थेषु क्रोशतो न शृणोति मे। कं नु सा देशमापन्ना वैदेही क्लेशनाशिनी। न हि तं वेद्मि वै राम यत्र सा तनुमध्यमा। लक्ष्मणस्य वच श्रुत्वा दीनः सन्तापमोहितः रामः समभिचक्राम स्वयं गोदावरीं नदीं। सतामुपस्थितो रामः क्व सीतेत्येवमब्रवीन्। भूतानि राक्षसेन्द्रेण वदार्हेण हृतामपि न तां शशंसूरामाय तथा गोदावरी नदी। ततः प्रचोदिता भूतैः शंसास्मै तां प्रियामिति। न च साभ्यवदत् सीतां पृष्टा रामेण शोचतां। रावणस्य च तद्रूपं कर्माणि च दुरात्मनः। ध्यात्वा भयात्तु वैदेहीं सा नदी न शशंसताम्। निराशस्तु तया नद्या सीताया दर्शने कृतः। उवाच राम सौमित्रीं सीता दर्शनकर्षितः। एषा गोदावरी सौम्य किञ्चिन्न प्रतिभाषते। किं नु लक्ष्मण वक्ष्यामि समेत्य जनकं वचः। मातरं चैव वैदेह्या विना तामहमप्रियं। या मे राज्यविहीनस्य वने वन्येन जीवतः। सर्वं व्यपानयच्चोकं वैदेही क्वनु सा गता। ज्ञातिपक्षविहीनस्य राजपुत्रीमपश्यतः। मन्ये दीर्घा भविष्यन्ति रात्रयो मम जाग्रतः। मन्दाकिनीं जनस्थानम् इमं प्रस्रवणं गिरिं। सर्वाण्यनुचरिष्यामि यदि सीता हि दृश्यते। एते मृगा महावीर्याः मामीक्षन्ते मुहुर्मुहुः। वक्तुकामा इव हि मे इङ्गितान्युपलक्षये। तांस्तु दृष्ट्वा नरव्याघ्रः राघव प्रत्युवाचः। क्व सीतेति निरीक्षन् वै बाष्पसमृद्धया गिरा। एवमुक्ता नरेन्द्रेण ते मृगा सहसोत्थिताः। दक्षिणाभिमुखा सर्वे दर्शयन्तो नभस्थलं। मैथिली ह्रियमाणा सा दिशं यामन्वपद्यत। तेन मार्गेण धावन्तः निरीक्षन्ते नराधिपं। येन मार्गं च भूमिं च निरीक्षन्ते स्म ते मृगाः। पुनश्च मार्गमिच्छन्तः लक्ष्मणेनोपलक्षिताः। तेषां वचन सर्वस्वं लक्षयामास चेङ्गितम्। उवाच लक्ष्मणो ज्येष्ठं धीमान् भ्रातरमार्तवन्। क्व सीतेति त्वया पृष्टाः यते मे सहसोत्थिताः। दर्शयन्ति क्षितिं चैव दक्षिणां च दिशं मृगाः। साधु गच्छावहै देव दिशमेतां हि नैऋतिं। यदि स्यादागमः कच्चिन् आर्यावासात् लक्ष्यते। बाडमित्येव काकुत्स्थः प्रस्थितो दक्षिणां दिशम्। लक्ष्मणानुगत श्रीमान् वीक्षमाणो वसुन्धराम्। एवं सम्भाषमाणौ तौ अन्योन्यं भ्रातरावुभौ। वसुन्धरायां पतितं
पुष्पमार्गम् अपश्यतां तां पुष्पवृष्टिं पतितां दृष्ट्वा रामो महीतले उवाच लक्ष्मणं वीरः दुःखितो दुःखितं वचः अभिजानामि पुष्पाणि तानि मानीह लक्ष्मण अपि नद्दानि वैदेह्यां मया दत्तानि कानने मन्ये सूर्यच्च वायुश्च मेदिनी च यशस्विनी अभिरक्षन्ति पुष्पाणि प्रकुर्वन्तो मम प्रियम् एवमुक्त्वा महाबाहुं लक्ष्मणं पुरुषर्षभः उवाच रामो धर्मात्मा गिरिं प्रस्रवणाकुलं कच्चिज्जिदिभृतां नाथ दृष्टा सर्वाङ्गसुन्दरीं रामारम्ये वनोद्देशे मया विरहिता त्वया क्रुद्धो ब्रवीद् गिरिं तत्र सिंहक्षुद्रमृगं यतां तां हेमवर्णां हेमाभां सीतां दर्शय पर्वत यावत् सानूनि सर्वाणि न ते विध्वंसयाम्यहम् एवमुक्तस्तु रामेण पर्वतो मैथिलीं प्रति दर्शयन्निव तां सीतां नादर्शयत राघवे ततो दाशरथी रामः उवाच च शिलोच्चयं मम बाणाग्निनिर्दग्धः भस्मीभूतो भविष्यसि असेव्यः सर्वदच्छैव निःसृणद्रुमपल्लवः इमां वा सरिदं चाद्य शोषयिष्यामि लक्ष्मण यदि नाख्याति मे सीताम् अद्य चन्द्रनिबाननम् एवं स ऋषितो रामः दिदक्षन्निव चक्षुषा ददर्श भूमौ निष्क्रान्तं राक्षसस्य पदं महत् त्रस्तया रामकाङ्क्षिण्याः प्राधावन्त्या इतस्ततः राक्षसेनानुवृत्तायाः मैथिल्या च पदान्यत ससमीक्ष्य परिक्रान्तं सीताया राक्षसस्य च भग्नं धनुश्च तूणी च विकीर्णं बहुधा रथं सम्भ्रान्तहृदयो रामः शशंस भ्रातरं प्रियम् पश्य लक्ष्मण वैदेह्याः शीर्णाकनकबिन्दवः भूषणानां हि सौमित्रे माल्यानि विविधानि च तप्तबिन्दुनिकाशैश्च चित्रैक्षदजबिन्दुभिः आवृतं पश्य सौमित्रे सर्वतो धरणीतलं मन्ये लक्ष्मण वैदेही राक्षसै कामरूपिभिः भित्त्वा भित्त्वा विभक्ता वा भक्षिता वा भविष्यति तस्या निमित्तं वैदेह्याः द्वयोर्विवदमानयोः बभूव युद्धं सौमित्रे घोरं राक्षसयोरिह मुक्तामणिचितं छेदं तपनीय विभूषितं धरण्या पतितं सौम्य कस्य भग्नं महद्धनुः राक्षसानामितं वक्स शूराणामथवापि वा तरुणादित्यसङ्काशं वैदूर्यगुलिकाचितं विशीर्णं पतितं भूमौ कवचं कस्य काञ्चनं छत्रं शतशलाकं च दिव्यमाल्योपशोभितं भग्नदण्डमिदं कस्य भूमौ सम्यक् निपातितं काञ्चनो रच्चदाच्छेमे पिशाचवदनाकराः भीमरूपा महाकायाः कस्य वा निहतारणे दीप्तपावकसङ्काशः द्युतिमान् समरध्वजः अपविद्धश्च भग्नश्च कस्य सङ्ग्रामिको रथः रथाक्षमात्राभिषिकाः तपनीयविभूषणाः कस्येमे विहता बाणाः प्रकीर्णा घोरकर्मणः शरावरौ शरैपूर्णौ विध्वस्तौ पश्य लक्ष्मण प्रदोदाभिषुहस्तोऽयं कस्यायं सारथिर्हतः कस्येमौ पुरुषौ व्याघ्र शयाते निहतौ युधि चामरग्राहिणौ सौम्य शोष्णीशमणिकुण्डलं पदवी पुरुषस्यैषा व्यक्तं कस्यापि रक्षसः
वैरं शतगुणं पश्य ममेदं जीवितान्तकम् सुघोरहृदयै सौम्य राक्षसै कामरूपिभिः हृतामृता वा सीता सा भक्षिता वा तपस्विनी न धर्मस्त्रायते सीतां ह्रियमाणां महावने भक्षितायां हि वैदेह्यां हृतायामभिलक्ष्मण के हि लोके प्रियं कर्तुं शक्ता सौम्यममेश्वराः कर्तारमपि लोकानां शूरं करुणवेदिनम् अज्ञानादवमन्येरन् सर्वभूतानि लक्ष्मण मृदुं लोकहिते युक्तं दान्तं करुणवेदिनं निर्वीर्य इति मन्यन्ते नूनं मां त्रिदशेश्वराः मां प्राप्य हि गुणो दोषः संवृत्तः पश्य लक्ष्मण अद्यैव सर्वभूतानां रक्षसामभवाय च संहृत्यैव शशिज्योत्स्नां महान् सूर्य इवोदितः संहृत्यैव गुणान् सर्वान् मम तेजः प्रकाशये नैव यक्षा न गन्धर्वाः न पिशाचाश्च न राक्षसाः नैव यक्षा न गन्धर्वाः न पिशाचा न राक्षसाः किन्नरा वा मनुष्या वा सुखं प्राप्स्यन्ति लक्ष्मण मामास्त्रबाणसम्पूर्णम् आकाशं पश्य लक्ष्मण निस्सम्पादं करिष्यामि ह्यत्यत्रैलोक्यचारिणां सन्निरुद्धग्रहकणम् आवारितनिशाकरं विप्रनष्टानलमरुद्भास्करद्युतिसंवृतं विनिर्मदितशैलाग्रं शुष्यमानजलाशयं त्वस्तद्रुमलतागुल्मं विप्रनाशितसागरं त्रैलोक्यं तु करिष्यामि संयुक्तं कालधर्मणा न तां कुशलिनीं सीतां प्रदास्यन्ति यदीश्वराः अस्मिन् मुहूर्ते सौमित्रे मम द्रक्ष्यन्ति विक्रमम् नाकाशमुत्पतिष्यन्ति सर्वभूतानि लक्ष्मण मम चापगुणोन्मुक्तैः बाणजालैर्निरन्तरम् अर्दितं मम नाराचैः ध्वस्तभ्रान्तमृगद्विजं समाकुलम् अमर्यादं जगत्पश्यात्य लक्ष्मण आकर्णपूर्णैरिषुभिः जीवलोकं दुरासदैः करिष्ये मैथिली हेतोः अभिषाचमराक्षसं मम रोक्षप्रयुक्तानां सायकानां बलं सुराः त्रक्ष्यन्त्यविमुक्तानाम् अमर्षा दूरगामिनां नैव देवानतैतेया न पिशाचा न राक्षसाः भविष्यन्ति मम क्रोधात् त्रैलोक्ये विप्रणाशिते देवदानवयक्षाणां लोकाये रक्षसामपि बहुधा निपतिष्यन्ति बाणौघै शकलीकृताः निर्मर्यादा निमान् लोकान् करिष्याम यद्य सायकैः कृतामृतां वा सौमित्रे न दास्यन्ति ममेश्वराः तथा रूपां हि वैदेहीं न दास्यन्ति यदि प्रियां नाशयामि जगत्सर्वं त्रैलोक्यं सचराचरं यावद्दर्शनमस्या वै तापयामि च सायकैः इत्युक्त्वा रोषतां राक्षः स्फुरमाणोष्टसम्पुटः वल्गलाजिनमापत्य जटाभारमबन्तयत् तस्य गृद्धस्य रामस्य तथा भूतस्य धीमतः त्रिपुरं जग्नुषः पूर्वं रुद्रस्येव बभौ तनुः लक्ष्मणाददचादाय रामो निष्पीड्य कार्मुकं शरमादाय सन्दीप्तं घोरमाशीविशोपमं सन्ददे धनुषि श्रीमान् रामः परपुञ्जयः युगान्ताग्निरिव क्रुद्ध इदं वचनमब्रवीत् यथा जरा यथा मृत्युः यथा कालो यथा विधिः नित्यं न प्रतिहन्यन्ते सर्वभूतेषु लक्ष्मण तदाहं क्रोधसंयुक्तः न निवार्योऽस्म्यः संशयम् पुरेव मे
चारुतदीमनिन्दितां दिशन्ति सीतां यदि नाद्य मैथिलीं सदेव गन्धर्वमनुष्यपन्नगं जगत्सशैलं परिवर्तयाम्यहम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे रामक्रोधो नाम चतुष्षष्टितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।